सदाशिव परिसरे शिक्षाशास्त्री प्रथम वर्ष पठामि। मम मार्गदर्शिका मो गोस्वामी। मम अद्य विषयः भाषायाः प्रकृति। प्रथमतः जानीमः किं नाम भाषा। भाषा मानवसमाजस्य अर्जित सम्पत्ति अस्ति, न तु पैतृक। भाषा परिवर्तनशील भवति। अनन्तरं भाषा अभिव्यक्तेः माध्यमः भवति। भाषा एका सामाजिक वस्तु वर्तते। तत्परं भाषा संक्रमणशील भवति। भाषा अर्जनीया भवति। भाषा एका नियमबद्ध व्यवस्था वर्तते। निरन्तरेभ्यः भाषायाः प्राप्ति भवति। भाषा कठिनात् सरलं प्रति गच्छति। तत्परमायति भाषायाः किमपि अन्तिमस्वरूपं नास्ति। तत्परं भाषा सर्वव्यापी अस्ति। भाषा परम्परागत भवति। भाषा क्रमबद्धा स्पष्टी भवति। तत्परमायति भाषाया अध्ययनं। भाषा अध्ययनस्य पद्धति त्रयं वर्तते। प्रथमतः आयाति वर्णात्मकम् अध्ययनं, तत्परमायति ऐतिहासिक अध्ययनं, तुलनात्मक अध्ययनं। प्रथमः जानीमः वर्णात्मक अध्ययनम्। एककालिके समये कोऽपि वर्णनाकरणं भाषा वैज्ञानिकी फ्रीडन् डी सुश्री एककालिक अध्ययनम् इति कथ्यते। परिस्थित्यानि अध्ययनं क्रियते। तत्परम् आयाति ऐतिहासिक अध्ययनं। नद्या सह तुलना क्रियते। ऐतिहासिन सह वर्तमान अपि सम्बन्धः स्थापन क्रियते। कालक्रमे अध्ययनम् अपि वक्तुं शक्यते। भाषा उत्पत्ति वैदिकसंस्कृतात्, लौकिकसंस्कृतात्, पाली, प्रकृति, अपभ्रंश। तत्परमायति तुलनात्मक अध्ययनं। भाषामध्ये तुलना क्रियते। एषः अध्ययनं प्राचीनतम भाषाणां तथा संस्कृतस्य ग्रीक्स् च आधुनिक भाषाणां सह अन्यभाषाणां च तुलनां कर्तुम् उपयुक्तम् अस्ति। भाषा विकासस्य अवबोधनं विविधाः भाषा विकासमार्ग अधिक स्पष्ट सहायक। तुलनात्मक भाषा अध्ययनम् एकं स्वभावः भाषाशास्त्रस्य अस्ति, यत्र भाषाणां तुलनायाः माध्यमेन तेषां विकासम् उपान्तरं तथा भाषा परिवर्तनं सम्बन्धानां विवेचनं क्रियते।